सुरवरमभिवन्द्यं सुन्दरं विश्वरूपं नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायणशङ्करात्मने ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर्धृतशङ्खचक्रः सशङ्खचक्रं रविमण्डलस्थितं कुशेशयाक्रान्तमनन्तमुच्युतं भजामिर्ध्वातपनात्ममूर्तं सुरोत्तमं चित्रविभूषितोज्ज्वलम् प्रधानमात्राय महायाधारं स्थाप्य तत्र त्रिकोणवृत्तं च षट्कोणं वृत्तयुग्मकं वसुकोणं तथा वृत्तं वादुसारं तथैव च भूवृत्तं मावाहयामि स्वः सवितृसूर्यनारायणमावाहयामि भूर्भुवस्वः सवितृसूर्यनारायणमावाहयामि स्थापयामि पूजयामि गृह्णयामि नमः गृह्णमावाहयामि स्थापयामि पूजं सूर्याय सूर्यमावाहयामि स्थापयामि पूजं आदित्यामावाहयामि स्थापयामि पूजं हृदयाय नमः हृदयसिक्मावाहयामि स्थापयामि पूजं ह्रीं श्रीः स्वाहा श्रीसिक्मावाहयामि स्थापयामि पूजं ॐ शिखाय शिखाय स्थापयामि स्थापयामि पूजं रास्त्रावडास्त्रसिक्मावाहयामि स्थापयामि पूजं मां राम्ये नमः राम्यमावाहयामि स्थापयामि पूजं महेश्वरेण महेश्वरीमावाहयामि स्थापयामि पूजं ॐ कौमार्ये नमः कौमारीमावाहयामि स्थापयामि पूजं ॐ वैष्णवे नमः वैष्णवीमावाहयामि स्थापयामि पूजं ॐ वाराह्ये नमः वाराहीमावाहयामि स्थापयामि पूजं ऐं माहेन्द्रे नमः माहेन्द्रीमावाहयामि स्थापयामि पूजं ॐ चामुण्डाय नमः चामुण्डामावाहयामि स्थापयामि पूजं महालक्ष्मी नमः महालक्ष्मीमावाहयामि स्थापयामि पूजं गुरुमावाहयामि स्थापयामि पूजं नीमावाहयामि स्थापयामि पूजं सूमावाहयामि स्थापयामि पूजं ह्रियमावाहयामि स्थापयामि पूजं मामावाहयामि स्थापयामि पूजं दिम्मावाहयामि स्थापयामि पूजं त्यम्मावाहयामि स्थापयामि पूजं ॐ मावाहयामि स्थापयामि पूजं ॐ मित्राय नमः मित्रमावाहयामि स्थापयामि पूजं रवये नमः रविमावाहयामि श्रीं गृह्णी सूर्यादित्यों सं सोममण्डलाय कामप्रतिष्ठोत्कलात्मने हरिहर ब्रह्मात्मक पद्मिने संज्ञाच्छायावशा समेत सवितृसूर्यनारायणस्य प्रधानपात्रामृताय नमः इति शुद्धोदकेन पूर्या महानाम्ने भृतगुंसग्स्पर्श्य व महानाम्निर्महामानाः महासोमः सस्वः देवे पर्जन्यसुवरेः पुत्रवत्वाय मे सुधा ॐ भूर्भुवस्वः ॐ बिभ्राट् बृहत्पेपतु सौम्यं मध्वायुर्दधद्यज्ञपातावविहृतं वाताजूतो यो अभिरक्षात्मना प्रजा पूपोषपुरुधाविराजते बिभ्राट् बृहत् सुभृतं वाजसातामं धर्मं दिवो धरुणे सत्यमर्पितम् अमित्रः वृत्रः तस्य हन्तामं ज्योतिर्जिज्ञासुरासापत्नः इदं श्रेष्ठं ज्योतिषां ज्योतिरुत्तमं विश्वजिद्धनजिदुच्यते बृहत् विश्वभ्राट् भ्राजो मयि सूर्यो दृशौरूपप्रदेशः ओजोच्युतं बिभ्राजन् ज्योतिषा स्वाहा रगच्चो रोचनं दिवः येनेमा विश्वा भुवनान्या भ्रूता विश्वकर्मणा विश्वदेव यावता ओम नमो नारायणाय ओम श्रीं गृह्णी सूर्यादित्यों भास्कराय विद्महे ज्योतिर्गराय धीमहि तन्नो आदित्य प्रचोदयात् ब्रह्मा इंद्रिय सवितृसूर्यनारायणब्रह्मणे महाशास्त्रनमस्कारं समर्पयामि ओम आयंगौरित्रयर्चस्य सूक्तस्य सार्पराज्ञर्षिः गायत्री छन्दस्सूर्यो देवता महासौरनमस्कारे विनियोगः ओम भूर्भुवस्वः ओम आयंगोः पृष्ठीरक्रमे दशानन्मातरं पुरः पितरं च प्रयन् स्वाहा अन्तश्चार्दरोचनास्य प्राणादापानति यक्षन्महिषोदिकं त्रिंशद्धाम विराजित वाक्पातङ्गाय धीयते प्रतिवस्तोरहद्युभिः ओम नमो नारायणाय ओम श्रीं गृह्णी सूर्यादित्यों भास्कराय विद्महे ज्योतिर्गराय धीमहि नमस्कारं समर्पयामि ओम भूर्भुवस्वः ओम स्मृतिः प्रत्यक्षमयतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं नदीव प्रभवात् काचित् अक्षय्यात्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सूरुस्सतेन निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरगुश्रिताः अनुशश्च महसश्च सर्वे समवयन्त्रितं सतये सर्वैः समाविष्टः ऊरुस्सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अनुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्वः प्रदृश्यते पटरो विक्लितः पिङ्गः एतद्वरुणलक्षणं यत्र एतदुपदृश्यते सहस्रं तत्र नीयते एकगुं हि शिरो नानामुखे कृत्स्नं तदृतुलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितं
षष्ठन्त्वेव दृह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्य तदन्ते अन्यत् विषुरूपे अहनीद्यौरिवासी विश्वाहिमाया अवसिस्वधावः भद्राते पूषन्निह रातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात् एतद्वै संवत्सरस्य प्रियतमकं रूपं योऽस्य महानर्ध उत्पत्स्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात् ओं नमो नारायणाय ओं श्रीं सूर्यादित्यं भास्कराय विद्महे महाजितकराय धीमहि तन्नो आदित्यः प्रचोदयात् हरिहर ब्रह्माण्डं विष्णुं विज्ञानध्यायो नमः शास्त्रं समर्पयामि ओं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाकृतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोऽर्णम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरेन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यमक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोऽख्येष चेतस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोधनदः कालो यमः सोमोऽख्यपाम्पतिः पितरोऽवसवस्साद्याख्यश्विनो मरुतो नमः वायुर्वह्निः प्रजाप्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनशम्भुस्त्वस्तामार्ताण्डांशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करोर्भिः अग्निगर्भोडिरेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदीरुग्यजुस्सामपारगः घनवृष्टिर्पामित्रो विन्ध्यवीधि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाग्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः।